आसत्ये न रजसा वर्तमानो निवेशयन्नमृतम् मत्यम् च हिरण्ययेन सविता रथेन देवो याति भुवना विपश्यन् अग्निम् दूतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाम् चतुष्पदामुत च द्विपदाम् निष्क्रीतो यज्ञियम् भागमेतु रायस्पोषाय जमानस्य सन्तु आप्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भवा वाजस्य सङ्गथे अप्सु मे सोमो अब्रवीदन्तर्विश्वाणि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्रा अक्षरा परमे व्योमन् अग्निर्मूर्धा दिव ककुत्पतिः पृथिव्या अयम् आपागम् रेतागम् सिजिन्वती स्यो न पृथिवी भवानृक्षरा निवेशनी यच्छा न शर्म सप्रधा क्षेत्रस्य पतिना वयगम् हितेनेव जयामसि गामश्वम् पोषयित्वा सनो मृडाति दृशे उद्भुज्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते सघं सृजेथा मयम् च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागं सीत्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदध्ये पदम् समूढमस्य पागं सुरे विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो स्नप्त्रे स्तो विष्णोस्युरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा बृहस्पते अतियदर्यो अर्हा आद्युमद्विभाति क्रतुमुज्जनेषु यद्दीद यच्छव सत्त प्रजा तदस्मासु द्रविणन्देः चित्रम् इन्द्रमरुत्व इह पाहि सोमं यथा शार्याते अभिभस्सु तस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवः प्रवशुक्राय भानवे भरद्वगम् हव्यं मतिञ्चाग्नये सुपूतम् यो दैव्यानि मानुषा जनुगुंषि अन्तर्विश्वानि विद्मना जिगाति इन्द्राणि मासु नारिषु सुपत्नी महमश्रवम् न ह्यस्या अपरञ्चन जरसा मरते पतिः इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिश्रवन्तु नः प्रजापते न त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते झूमस्तन्नो अस्तु वयग्स्याम पतयोरयीणाम् इमं यमप्रस्तरमाहि सीदाङ्घ्रिरोभिः पितृभिः संविधानः आत्वा मन्त्रा कविशस्तावहन्त्वेन राजन् हविषा मादयस्व कयानश्चित्र आभुवदूती सदा वृधः सका कया सचिष्ठया वृता आयङ्गौः पृश्निरक्रमीदसनन्मातरम् पुनः पितरम् च प्रयन्त्सुवः यत्ते देवी निर्हृतिरा बबन्धदामग्रीवाः स्वविचत्यम् इदन्ते तद्विष्याम्यायुषो न मध्या तदा जीवः पितुमद्दि प्रमुक्तः केतुम् कृण्वन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजायता ब्रह्मा देवानाम् पदवी कवीनाम् ऋषिर्विप्राणाम् महिषो मृगाणाम् स्येनो गृध्राणागस्वधितिर्वणा नागम् सोम पवित्रमच्चेतिरे भन्ने सचित्रचित्रम् चितयन् तमस्ते चित्रक्षत्र चित्रतामम् वयोधाम् चन्द्रम् रयिम् पुरुवीरम् बृहन्त चन्द्र चन्द्राभिर्गृणते युवस्व